प्रणम्यं शिरसा देवां गौरीपुत्र विनायकां भक्तावासे स्मरे नित्यमायुषमर्षेदये प्रथम वक्रकुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचम च षष्ठं विकटमेव च सप्तम विघ्नराजं च धूम्रवर्णं तथाटकं नवम बालं चन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यया पठे नरः न च विघ्नभय तस्य सर्वसिद्धिकरं प्रभो विद्यार्थे लभते विद्या धनार्थे लभते धन पुत्रार्थे लभते पुत्र मोक्षार्थे लभते गति जपेत् गणपति स्तोत्रं षड्विमासं फलं लभेत् संवत्सरे सिद्धिं च लभत्रेण संचय अष्टेभ्यो ब्राह्मणेभ्यो च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वगणस्य प्रसादतः ॐ गं गणपतिः